Naraniam chapter 85. ततो मगधभूभृता चिरनिरोधसङ्क्लेशितं शताष्टकयुतायुतद्वितयमीश भूमिभृता अनाथशरणाय ते किमपि पूरुषं प्राहिणोत् अयाचत समागधक्षपणमेव किं भूयसा ययासुरभिमागधं तदनु नारदोदीरिरात् युधिष्ठिरमखोद्यमात् उभयकार्यपर्याकुलः विरुद्धजयिनोद्वरात् उभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेथ युधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहः भक्तदासायितं भवन्तमयिमागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो ययाच समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन संग्रामयन् निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरससुतं पवनजेन निष्पाटितं विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहान् अपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाद्वरं प्रसन्नभृतकीभवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पते द्विजपदावनिजादिकं चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुतगतः स धर्मात्मजः व्यदत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सपदि चेदिपो मुनिनृपेषु तिष्ठस्वहो सभाजयति को जड पशुप दुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन् आसनात् उदापततुदायुध समपतन्नमुं पाण्डवाः निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरो दनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकताम् अधृतयोगिनां दुर्लभां ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो धुतमना सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमात् अभ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावजुजृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि माम् आमयात् नारायण अखिलगुरो भगवन्नमस्ते।